धर्मसनातनः एषादेशः एषोपदेशः एतत् अनुशासनम् एवम् अनुशासितव्यम् एवम् उपासितव्यम् यज्ञधर्मं चरामि दानधर्मं चरामि तपोधर्मं चरामि कर्मधर्मं चरामि स्वाध्यायधर्मं चरामि प्रजापतये स्वाहा प्रजापतये इदं नमः। ఇప్పుడు ఒక 2 నిమిషాలు అగ్నినాలే అలా చూస్తూ ఇష్టదైవాన్ని గుర్తు చేసుకోండి. फाइव टू 10 मिनट्स కనెక్ట్ ఎక్కడైనా చేయొచ్చు, ఏదైనా చేయొచ్చు, ఎక్కడైనా మన ఇష్టం అది. अस्पष्टं जगदास्पष्टं तत्त्वज्ञानविवेचनम् अन्यत्र लभ्यते किन्तु प्रमाणं परमं श्रुति तच्चक्षुदेवहितं पुरस्तात् शुक्रमुच्चरेत् पश्येम शरदशतं जीवेम शरदशतं शृणुयाम शरदशतं प्रब्रवाम शरदशतम् अधीनास्याम शरदशतं श्रूयश्च शरदशतात्।